हनुमान् श्रीपदो वायुपुत्रो रुद्रो रघोचरः अमृत्यवीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणशूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशकः शिव शर्वत्परो व्यक्तो व्यक्ता व्यक्तो धराधरः पिङ्गकेश पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्त विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर् विश्वाकारश्च विश्वपः विश्वात्मा विश्वा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः प्लवङ्गमकविश्रेष्ठो ज्येष्ठो विद्यावने चरः बालो वृद्धो युवातत्वम् तत्त्वगम्यः सुखो यजः अञ्जनासोऽनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवः स्वर्मर्घलोको जनो लोकस्तको व्ययः सत्य ओकारगम्यश्च प्रणवो व्यापकोमलः शिवो धर्म प्रतिष्ठाता रामेष्ठ बल्गुणप्रियः पूर्ण कामो धरापतिः शरणागतवत्सलः जानकी प्राणदाता च रक्षप्राणापहारकः पूर्णसत्त्व पीतवासा दिवाकर समप्रभः द्रोणहर्ता शक्तिनेता शक्ति रक्षोघ्नो रामदूतश्च शाकिनी जीवहारकः भो भुक्कारः तारातिर्गर्वपर्वतवेदरः हेतुर्मान् रांशु च विश्वभर्ता जगद्गुरुः जगत्राता जगन्नाथो जगदीशो जनेश्वरः जगत्पिता हरिश्रीशो गरुडस्मयभञ्जनः पार्थध्वजो वायुपुत्रो अमितपुच्छोऽमितप्रभः ब्रह्मपुच्छ परब्रह्म पुच्छो रामेष्ट एव च सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पसायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मति सद्गतिर्भुक्ति मुक्तिदकीर्तिदायकः कीर्ति कीर्ति पदश्चैव समुद्र श्री शिवः उदधिक्रमणो देवः संसारभयनाशनः वार्दि बन्धन विश्व जेता विश्वप्रतिष्ठितः लङ्कारि कालपुरुषो लङ्के शक्रिहभञ्जनः भूता वासो वासु वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामदूतः कृष्णश्च लङ्का कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ता च मूर्तिग्रह ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुली माली लाङ्गु राक्षसः वीरो वीरमारोजयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिः जगत्पावन देवेशोजितरोधश्च रामभक्तिविधायकः ध्याता ध्येयुनभः साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरो पिप्पलाश्रयसिद्धिदः सुहृत्सिद्धाश्रयः कालः कालभक्षकभर्जितः लङ्केश निधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्रिह प्रलयान्तकः कपिलः का कपिशः पुण्य राशिर्द्वादश राशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीता जीवनहेतुकः रामध्येयो ऋषिकेशो विष्णुभक्तो जटीबलि देवारि होता कर्ता हर्ता जगत्प्रभुः नगर ग्राम शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमाशद्दुराराध्यः तपः साध्यो मरेश्वरः जानकी तापहर्ता तापहर्तापरात्परः वाङ्मयः सदसद्रुपः कारणम् प्रकृतिः परः भाग्यदो निर्मलो नेता पुच्छ लङ्का यादुधानो बद्धो या तु धाना छायापहारि भूतेशो लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोध क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदः भक्तानुकम्पि विश्वेश पुरुहूतः पुरन्दरः अग्निर्विभाव यमो निर्नृतिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुकाव्यो शनैश्चरः राहुकेतुर्मरुद्धोता धाता हर्ता समीरजः मशकीकृत देवारिः दैत्यारिर्मधुसूदनः कामः कपि कामपालः कपिलो विश्वजीवनः भागीरथिपदाम्भोजः सेतुबन्ध विशारदः स्वाहा स्वधा हि हव्यकव्यप्रकाशकः स्वप्रकाशो महावीरो नगुश्चामित विक्रमः प्रणिनोडी न गतिमा सद्गति स्पृशोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपापा निष्कलङ्कश्च महान् महदहङ्कृतिः खम् वायुः पृथिवी वह्निर्दिक्काल एव च क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरणमयः पुराणश्च केचरो भूचरो मनुः हिरण्यगर्भ सूत्रात्मा राजराजो विशाम्पतिः वेदान्त वेद्योद्गीतश्च वेद वेदाङ्गपारगः प्रतिग्रामस्थितः साध्य स्फूर्तिदाता गुणाकरः नक्षत्रमालीभूतात्मा सुरभिकल्पवादवः चिन्तामणिर्गुणनिधिः प्रजापतिर्नुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान्शार्वरीपतिः किलि किल्या भूतप्रेतपिशाचकः ऋणत्रय हरः सूक्ष्मः स्थूलः सर्वगतः पुमान् अपस्मार हरस्मर्ति श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारम् कपीश्वरः नादरूपः परब्रह्म ब्रह्म ब्रह्म ब्रह्मा पुरातनः एको नैको जनः शुक्ल स्वयं ज्योतिर्नाकुलः ज्योतिर्ज्योतिर्नादिश्च सात्विको राजसत्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशा बृहद्धनुर्बृहत्पादो बृहन्मूर्दा बृहत्स्वनः बृहत् कर्णो बृहन्न्यासो बृहन्नेत्रो बृहद्गलः बृहद् यत्नो बृहच्चेष्टो बृहत् पुच्छो बृहत्करः बृहद् गतिर्बृहत् सेव्यो बृहल्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्थितः श्रीदो दिव्यौषधवशः खगः शाखामृगः कपिन्द्रश्च पुराणः श्रुतिसञ्चरः चतुरो ब्राह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः पराजितो जिता राशिः सदानन्दश्च ईशिता गोपालो गोपतिर्गुप्ता कलिः कालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाता च तत्त्वज्ञः तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो युक्ताकारुजयप्रदः प्रलयोमितमायश्च मायातीतो विमत्सरः माया निर्जितरक्षश्च माया, माया निर्मितविश्वपः मायाश्रयश्च निर्लेपो माया निर्वञ्चकसुखः सुखी सुखप्रदो नागो महेश कृतसंस्तवः महेश्वरः सत्यसङ्घः शरभः करिपावनः रसोरसज्ञसम्मानः तपश्चक्षुश्च भैरवः ग्राणो गन्धस्पर्शनञ्च स्पर्शोऽहङ्कारमानदः नेति नेतिति गम्यश्च वैकुण्ठभजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासः मृगुर्वसिष्ठश्च वनः तुम्बुरुर्नारदोमलः विश्वक्षेत्रं विश्वबीजम् विश्वनेत्रश्च विश्वपः याजको यजमानश्च पितरस्तथा श्रद्धा बुद्धिक्षमातन्द्रा मन्त्रो मन्त्रयुतस्वरः राजेन्द्रो भूपतीकण्ठ माली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपकीशपो भ्राता पिता माता च मारुतिः सहस्रशीर्षा पुरुषः सहस्रपात कामजित् कामदहन कामकाम्यफलप्रदः मुद्रहारी रक्षोघ्नः क्षितिभार हरोवलः नखदंश्रायुधो विष्णु भक्तो भयवरप्रदः दर्पः दर्पदो दृप्तः शतमूर्तिः अमूर्तिमान् महानिधिर्महाभोगो महाभोगो महार्थदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा, रत्ननाह कृतागमः अम्भोधिलङ्घनः सिंहो नित्यो धर्म प्रमोदनः जितामित्रो जय सामो विजयो वायुवाहनः जीवदाता सहस्रांशुः मुकुन्दो भूरि दक्षिणः सिद्धार्थसिद्धिदः सिद्ध सङ्कल्पसिद्धिहेतुकः सप्त सप्तर्षिगणवन्दितः सप्ताभिलङ्घनो वीरः सप्त सप्ताङ्गराजसुखदः सप्त मात्रनिषेवितः सप्त लोकैकमुकुडः सप्त छन्दोनिधि सप्त छन्द सप्त जनाश्रयः सप्त सामोपगीतश्च सप्त पाताल संश्रयः मेधाविकीर्तिदशोक हरिदौर्भाग्यनाशनः करो भर्गो दोषघ्नपुत्र पौत्रदः प्रतिवादीमुखस्तम्भो दुष्टचित्तप्रसादनः पराभिचार शमनो दुःखग्नो बन्ध मोक्षदः नवद्वार पुराधारो नवद्वार निकेतनः नरनारायणस्तुत्यो नरनाथो महेश्वरः मेखली कवचि खड्गी राजिष्णुर्विष्णुसारथिः बहुयोजन विस्तीर्ण उच्छपुच्छ हतासुरः दुष्टग्रह निहन्ता च पिशाच ग्रहघातुकः बालग्रहविनाशी च धर्मो नेता कृपाकरः उग्रकृत्योग्रवेगश्च उग्रनेत्रशतक्रतुः शतमन्युस्तुतस्तुत्य महातेजो महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोघ्नहस्तु ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामोपरात्मकः समीरतन यो बोधा तत्त्वविद्याविशारदः अमोघोमोघवृद्धिश्च इष्टोनिष्टनाशकः अर्थो अर्थोऽनर्थाबहारी च समर्थो रामसेवकः अर्थी धन्यसुरारातिः पुण्डरी काक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशि सुरेश्वरः धारको नित्य सेतुकृद्रामसारथिः आनन्द परमानन्दो मत्स्य कूर्मो शमः वराहो नारसिंहश्च वामनो जमदग्निजः रामकृष्णः शिवो बुद्ध कल्की रामाश्रयो हरः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्ष सुराध्यक्षो विश्रमो जगताम् पतिः जगन्नाथ कपि श्रेष्ठ सदाश्रयः सुग्रीवादिस्तु दक्षान्तः सर्वकर्म प्लवङ्गमः नखदारितरक्षश्च नखायुधविशारदः कुशल सुधरः शेषो वासुकिस्तक्षकस्वरः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनाशनः कैवल्यदीपकैवल्यो किल्या रावहताराति गर्वपर्वतभेदनः वज्राङ्गुवज्रवेगश्च भक्तो वज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापसवनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नाना चेष्टो यचञ्चलः सुस्वस्थोष्टास्य हा दुःख शमनः पवनात्मजः पावनः पवनः कान्तो भक्तागः बलः नादसंहृत राक्षसः क्षरो क्षरो विनीतात्मा वानरेश सताङ्गतिः श्रीकण्ठ श्रीकण्ठश्च सहाय सहनायकः अस्थूलस्त्वननुर्भर्गो देवः संसृतिनाशनः अध्यात्मविद्यासारश्च अध्यात्मकुशलः सुधिः अकल्मषः सत्यहेतु सत्यगः सत्यगोचरः सत्यगर्भः सत्यरूप सत्यसत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः सुधिः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृत मैनाकवन्दितः सूक्ष्म दर्शनो विजयो जयः क्रान्तदिग्मण्डलो रुद्रः प्रकटीकृतविक्रमः प्रसन्नात्मा हृस्वनाशो मृकोदरः लम्बोष्टकुण्डलीचित्र मालियोगविदाम्बरः विपश्चित् कविरानन्द विग्रहोऽनन्यशासनः फल्गुनीसूनुरव्यग्रो योगात्मायोग तत्परः योगवेद्यो योगा योगकर्ता योगयो निर्दिगम्बरः अकारादिक्षकारान्त वर्गनिर्मितविग्रहः उलु सिंह संस्तुतः परमेश्वरः श्लिष्टजङ्घ श्लिष्टजानु श्लिष्टपाणि शिखाधरः सुशर्मामितशर्मा च नारायण परायणः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णु स्थाणुरेव च हरिरुद्रानुकृद्वृक्ष कम्बनो भूमिकम्पनः गुणप्रवाहसूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसि रुक्मवर्णः कपालभृत अनाकुलो भवो पायो न पायो वेदपारगः अक्षरः पुरुषो लोक नाथो रक्ष प्रबुर्दृढः अष्टाङ्गयोगफलबुक सत्यसन्धत्पुरुष्टतः श्मशानस्थान निलय प्रेत विद्रावणक्षमः पञ्चाक्षर पञ्च मातृकोरञ्जन ध्वजः योगिनी वृन्दवन्द्यश्च शत्रुघ्नोऽनन्त विक्रमः ब्रह्मचारीन्द्रिय रिपुर् धृतदण्डो दशात्मकः अप्रपञ्च सदाचार शूरसेन विदारकः वृद्ध प्रमोदश्चानन्द सप्त जिह्वापतिर्धरः नवद्वार पुराधार प्रत्यग्रसामगायकः षट्चक्रधाम स्वर्लोको भयहृण्मानदो मदः सर्ववश्यकरः शक्तिर्नेता चानन्तमङ्गलः अष्टमूर्तिर्धरो नेता विरूपस्वर सुन्दरः धूमकेतुर्महाकेतु सत्यकेतुर्महारथः नन्दिप्रियस्वतन्त्रश्च समरप्रियः षट् कलः शर्व सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्म, धर्म प्रदोर्थदः पञ्चविंशति तत्त्वज्ञ तारक ब्रह्म तत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वा मालिगर्भो निशाचरः रक्ताम्बरधरो रक्तो रक्तमाला विभूषणः वरमाली शुभाङ्गश्च श्वेत श्वेताम्बरो युवा जयो जय परिवारः सहस्रवदन कविः शाकिनी डाकिनी यक्ष रक्षो भूतौ गभञ्जनः सद्यो जातः कामगतिर् ज्ञानमूर्तिर्यशस्करः शम्भुतेजा सार्वभौमो विष्णुभक्त प्लवङ्गमः चतुर्नवति मन्त्रज्ञ पौनस्त्यबलदर्पः सर्वलक्ष्मीप्रद श्रीमान् अङ्गद पीडितः स्मृतिर्बीजम् सुरेशानः संसारभयनाशनः उत्तम श्रीपरीवार श्रीभूदुर्गा च कामदृक सदा नीलप्रियो नीलवर्णो नीलवर्णप्रिय सुहृत् रामदूतो लोकबन्धु रन्तरात्मा मनोरमः श्रीराम ध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पाराबार गतिर्गुरुः समस्त लोकसाक्षी च समस्त सुरवन्दितः सीता समेत श्रीराम पारसेवाधुरन्धरः इति श्री आञ्जनेयसहस्रनामस्तोत्रम् सम्पूर्णम्